अच्छे चला अद्भुत जी हेलो हेलो माय टेस्टिंग हेलो चेक 1 2 3 चेक हेलो हेलो राइट साइड నొక్కదో నాకు కావాలంటే ఇల్లదు లెఫ్ట్ సైడ్ నొక్కమన్నా అది ఆన్ ఆఫ్ గురుగారు సిగ్నల్ చేంజ్ అయ్యిందండి ప్రెస్ చేసేశారు మోటు కొద్దిగా కిందికనే హ్యాండిల్ చేసుకోండి మైక్ ని కొద్దిగా కిందికనే హ్యాండిల్ చేసుకోండి सर्वत्वाय नाना रूपा भवन्ति तस्मान् नाना रूपा पशवः बहुरूपा भवन्ति तस्मान् बहुरूपा पशवः समृद्धे सोमो वा एतस्य राज्यमादत्ते राजा सन् राज्य वासो मे नयजते देवस्वामेताने हवे गुंशे भवन्ते एतावन्तो वै देवानागं सवाः त एवास्मै सवान् प्रयच्छन्ति तैनं पुनस्व वन्दे राज्याय देवसो राजा भवति पूर्णा पश्चादत पूर्णा पुरस्ताद उन्मध्यतः पौर्णमासीदिगाय तस्यां देवा अधि संवसन्तः उत्तमेनाक इह मादयन्ताम् देवीं वाचमजनयं तदेवाः तां विश्वरूपाः पशवो वदन्ति सानामन्द्रे समोर्जन्दुहाना धेनुर्वागस्मानुपसृष्टतैतो यद्वाग्वदन्त्यविचेतनानि राष्ट्रे देवानान्यशसादमन्द्रा तदस्रौर्जन्दुदेहे पयागंसि पश्चिदस्याः परमञ्जगाम गौरीमिमाय सलिला नितक्षति एकपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूषे सहस्राक्षरा परमे व्योमन् सक्तुमिव तितौ न पुनन्तो यत्र धीरा मनसा वाचमक्रता
अत्र सखाय सख्यानि जानते भद्रेशा लक्ष्मीर्निहिताधिवाचे प्रणो देवी सरस्वतीवाजे फिर्वाजिनेवते नेनामवित्र्यवतो आनो दिवो बृहतः पर्वतादा सरस्वती यजतागन्तो यज्ञम् हवन देवी जुजुषाणा घृता चे सग्मान्नो वाच मुसते शृणोतु राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् काम कामाय मह्यम् कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः पर्याप्त्या अनन्तरायाय सर्वस्तमाते रात्र उत्तममहर्भवति सर्व सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलेनस्य यः परः स महेश्वरः श्रीचण्डिकापरमेश्वर्यै नमः वेदोक्तमन्त्रपुष्पं समर्पयामि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणा पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देवि शरणागतात्सले अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वरि ॐ सर्वभूताय दादे विभुक्तिमुक्तिप्रदायिने त्वं स्तुता स्तुत एका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवि नारायणे नमोऽस्तुते।